हरि ओं नमस्कारः। मम नाम पद्मावती। अहं तेलंगाणा प्रान्तस्य प्रान्तगणसदस्या अस्मि। संस्कृताय जीवनं, प्रवासः, सरलसंस्कृत सम्भाषणशिबिराणां चालनं, बालकेन्द्रचालनं, बालकेन्द्रविषये किञ्चित् अभिरुचि अस्ति। अस्माकं गृहं संस्कृतगृहं। सर्वे मम गृहम् इत्युक्ते संस्कृतगृहे सदस्याः भवन्तु इति अहं प्रार्थये। इदानीं सम्प्रति अहं श्रीमान् नल्लान् चक्रवर्तल तिरुवङ्गलाचार्य महोदयस्य NCT आचार्यरूपेण प्रसिद्धः तस्य महोदयस्य विषयं वक्तुम् अहं प्रयासं करोमि। अयं महाशयः LIC मध्ये उद्योगं कृत्वा पदवीनिवृत्तः। अयं महाशयः भाग्यनगरस्य महदीपट्टणे LIC कालनी मध्ये निवसति। अयं महोदयस्य गृहे नित्यम् अनुनित्यं संस्कृतपाठान् प्रचलन्ति। अयं महोदयस्य गृहं संस्कृतगृहम् एव न, सङ्गीतसाधनामयकुटुम्बः महोदयस्य कुटुम्बः। अयं महोदयः आल् इण्डिया रेडियो मध्ये पञ्चकाव्यान् पाठितवान्। अनन्तरं संस्कृतभारतीं प्रविश्य संस्कृतं पठित्वा व्याकरणं पठित्वा व्याकरणम् अष्टाध्यायी सूत्रपाठान् पाठयन् अस्ति। गृहे उपविश्य विना विवक्षया अष्टाध्यायी रूपेण पाठयन् भवति। केवलं व्याकरणमेव न, अन्यशास्त्राणि अपि बोधयन् भवति। विशेषतया आचार्यसंस्कृतं ये पठितुम् इच्छन्ति ते सर्वे अपि महोदयस्य साहाय्यमेव स्वीकुर्वन्ति। सम्प्रति महाशयः विश्वसंस्कृतसमितेः अध्यक्षः। अस्माकं संस्कृतभारत्याः तेलंगाणाप्रान्तस्य न्यासस्य ट्रस्ट रिजिस्ट्रेशन् कृत्वा 1999 तमवर्षे तस्याः अभिवृद्धेः विशेषपरिश्रमं कृतवान्। सः व्यवस्थापकः अध्यक्षः अपि अस्ति। सः महोदयः ज्ञानवृद्धः। सः यद्यपि सः 80 वयस्कः वृद्धः, तथापि सः बालकः इव, युवकः इव संस्कृतकार्यं साधयन् अस्ति। अयं महोदयः सरलः। महोदयस्य विषये इतोपि अधिकं वयं ज्ञातुम् इच्छामः। तर्हि श्वः सायङ्काले इत्युक्ते जून् 2, 2020 सायङ्काले 5:30तः 6:30पर्यन्तम् इत्युक्ते 5:30 to 6:30 पर्यन्तं संस्कृतभारत्याः ज्ञानधाराद्वारा अन्तर्जाल माध्यमेन वयं द्रष्टुं शक्नुमः। मुखपुस्तकम् इत्युक्ते फेस्बुक, ट्विटर, यूट्यूब माध्यमेन वयं श्रोतुं शक्नुमः, द्रष्टुं शक्नुमः। महोदयस्य वैशिष्ट्यं ज्ञातुं सर्वे आगच्छन्तु, शृण्वन्तु, पश्यन्तु कृपया। जयतु भारतं, जयतु संस्कृतं। संस्कृतभारतं, समर्थभारतं। धन्यवादः। श्रीमते हयग्रीवाय नमः।
अद्य संस्कृतस्य वैशिष्ट्यं प्रति मम विचारान् किञ्चित् प्रकटयिष्यामि। संस्कृतभाषा अत्यन्तं प्राचीना भाषा, समृद्धा च, वैज्ञानिकं च, विश्वव्यापी च, सर्वैः विद्वद्भिः विश्वविख्यातैः बहुधा प्रशंसितम्, अवश्य शिक्षणीयम् इति प्रोक्तम्। अस्य वैशिष्ट्यस्य प्रथमतः एवम् उच्यते, एषा जननी न केवलम् अस्माकं देशभाषाणाम् अपितु इंडो यूरोपियन लैंग्वेज फैमिली इति यदुच्यते तस्य च मातृका। विशेषतः भारतीयानाम् आत्मनः व्यक्तीकरणं संस्कृतेनैव भवति। भारतीयानाम् आत्मगौरव स्वाभिमानस्य महत्वाकांक्षायाश्च उदयस्य निमित्तं भवति। अस्य वैज्ञानिकता, अस्य साहित्यस्य विशालता, तस्मिन् प्रतिपादित उदात्त विचाराणाम् अभिज्ञानं स्वराष्ट्रस्य प्राचीन वैभवस्य ज्ञानप्राप्त्या राष्ट्रीय स्वाभिमानं जागरयति। राष्ट्रस्य महत्तर भविष्यस्य निर्माणाय एषा भाषा प्रेरिका भवति। संस्कृतस्य वर्णमालायाः ज्ञानेनैव महान् बुद्धिविकासः, वैज्ञानिक दृष्टिकोण विकासः च लभ्यते। उदाहरणम्, अस्य स्वराणां रचना, व्यञ्जनानां रचना, विविध शब्दानाम् उत्पत्तिः, तेषां वर्गीकरणं, कण्ठ्याः, तालव्यानि, मूर्धन्याः, दन्त्याः, औष्ठ्याः, ऊष्माणि, अनुनासिकाः, सवर्णाक्षराणि इत्यादयः। कश्चन लिंग्विस्ट विश्वविख्यातः तेनोक्तं, the invention of consonants is the proof of Hindu genius. अस्य तुलना आंग्लभाषायाः 26 वर्णात्मिका आंग्लभाषायाः कृता चेत् संस्कृतस्य महोन्नत्यं ज्ञायते। प्रसिद्धा आंग्लनाटककर्ता जॉर्ज बेर्नार्ड शॉ आंग्लस्य वर्णमालायाः अपर्याप्तिं प्रकट्य तस्य ग्रन्थ विक्रयणेन आर्जित धनस्य एकं न्यासं कृत्वा भाषायाः वर्णानां वैपुल्य साधनाय तस्य व्ययः भवतु इति तस्य मरणानन्तर विज्ञापने अलिखत्। संस्कृताध्ययनेन शुद्ध उच्चारणाय जनाः चमन्ते। मुखशुद्धिः, वाण्याः परिष्कारः,
सूक्ष्म चिन्तनाशक्तिश्च लभ्यते। संस्कृताध्ययनं नाम केवलं कस्याश्चित् भाषायाः अध्ययनमात्रं नास्ति, प्रत्युत तत् भाषामाश्रित्य परमोत्तमसंस्कृतिः यदस्ति तस्याः बोधः भवति। भारतीय इतिहासस्य परिज्ञानं च भवति। तेन च पुनः अस्माकं पूर्वजानां गरिम्नः बोधः भवति। एवं संस्कृतज्ञानं नाम भारतीय आत्मनः बोधः एव। यस्य कस्यापि नाम यस्य कस्यापि देशस्य भाषायाः नाम तद्देशस्य नाम अनुसृत्य भवति। परं संस्कृतमिति नाम्नः कश्चन देशः नास्ति एव। एवं तर्हि एषा विश्वस्य भाषा इति मन्यामहे, अथवा संस्कृतस्य नामान्तरं भारती भाषा इति वक्तुं शक्येत। तस्मादेव संस्कृतज्ञानां समस्त भारतं प्रति आत्मीयताभावं जागरयत्येव। संस्कृतं भारतदेशे वर्तमान विभिन्नतानाम् एकसूत्रेण बद्ध्वा तद्बन्धं दृढतरं करोति। संस्कृतभाषायां विहितं धार्मिक नैतिक आध्यात्मिक उपदेशसारं समस्त भारतीयान् सूत्रबद्धं कृत्वा सर्वान् भारतीयान् राष्ट्रहिताय समाजहिताय च प्रचोदयति। संस्कृतभाषाज्ञानम् इतरेतरभाषाणाम् अध्ययनार्थिनां बहु सहायकं भवति। भाषासु मधुरा मुख्या दिव्या गीर्वाण भारती इति विदेशीयानां प्रशंसापात्रमासीत्। सन्दर्भे अस्मिन् दण्डिकवेः सूक्तिः संस्कृतं नाम दैवी वाक् अन्वाख्याता महर्षिभिः इति वाक्यं स्मरणीयम्। संस्कृतरचनानां पदलालित्यं नादसौन्दर्यं श्रुतिमाधुर्यं च अनुभवैकवेद्यमेव, न तु श्रुतिमात्रगोचरं भवति। पाणिनेः जैमिनेश्चैव व्यासस्य कपिलस्य च कणादस्य अक्षपादस्य दर्शनानि षडेव हि इति आर्योक्तिः। एषः श्लोकः संस्कृते निबिडस्य अनितरसाध्यविज्ञानं प्रदर्शयति। प्राचीनाः केचन शास्त्रज्ञाः एवं रीत्या तेषां नामानि भवन्ति। आपस्तम्भ कात्यायनश्च गणितशास्त्रप्रवर्तकौ, आर्यभटः भास्कराचार्यश्च बीजगणितस्य प्रवर्तकौ, भोजः वास्तुविज्ञानप्रवर्तकः, युक्तिकल्पितमिति नौकानिर्माणशास्त्रग्रन्थः, पराशरः गर्गः वररुचिश्च प्राणिविज्ञानशास्त्रप्रवर्तकाः, कणादः परमाणुशास्त्रस्य प्रवर्तक आसीत्। संस्कृतज्ञानम् अस्मान् मिथ्या विश्वासेभ्यः दम्भपाखण्डादिभिः बिडालव्रताच्च अज्ञानान्धकाराच्च दूरीकरोति। तादृशानां घातकत्वाच्च अस्मान् रक्षति। किंचिद्वा व्याकरणज्ञानं जनान्
अपशब्दसञ्चयात् निवारयति। वाग्योगवित् दुष्यति चापशब्देन इति पतञ्जलेः वाक्यम्। धर्मो रक्षति रक्षितः इति उच्यते। संस्कृतसाहित्ये सत्याहिंसादि सर्वोच्च मानवीय गुणानां प्रतिष्ठापनं कृत्वा धर्मरक्षकाय भवति। सर्वासां कलानां प्राथमिक ज्ञान प्रतिपादित ग्रन्थाः संस्कृते एव वर्तन्ते। संगीत, नृत्य, वास्तु, शिल्पकला, चित्रकला, दृश्य श्रव्य काव्यकला किं बहुना सर्वविदित विषयानां ज्ञान भाण्डागारं नाम संस्कृतमेव न तु अन्यत्। विश्वकल्याणाय प्रबोधकानां सूक्तीनां भाण्डागारं च। वसुधैव कुटुम्बकम् एकं सत् विप्राः बहुधा वदन्ति। आहार निद्रा भयमैथुनं च सामान्यमेतत् पशुभिर्नराणां धर्मो हि तेषाम् अधिको विशेषः धर्मेण हीनाः पशुभिः समानाः इत्यादि निरंतर प्रबोधक श्लोकाः वर्तन्ते। नात्वहं कामये राज्यं न स्वर्गं न पुनर्भवं कामये दुःखतप्तानां प्राणिनाम् आर्तिनाशनम् इति कार्योक्तिः। मातृवत् परदारेषु परद्रव्येषु लोष्ठवत् आत्मवत् सर्वभूतेषु यः पश्यति सः पंडितः। सत्यं ब्रूयात् प्रियं ब्रूयात् मा ब्रूयात् सत्यम अप्रियम् इदं च नानृतं ब्रूयात् एष धर्मः सनातनः इत्यादि अत्यंत प्रबोधनात्मक श्लोकाः संस्कृत साहित्येनेव वर्तन्ते। संस्कृत साहित्यं शीलं ब्रह्मचर्यं पातिव्रत्यं सतीत्वं सन्यासः जीवन्मुक्तिः सर्वस्वदानं पंचमहायज्ञाः सप्तमहाव्रतानि रामराज्यं दैवी संपत्तिः अष्टांगयोगः इत्यादिभिः जीवनस्य परमार्थतां प्रतिपादयति। संस्कृत शिक्षा द्वारा वयं बालबालिकासु विनयः, गुरुजनानां प्रति आदरभावः, व्यसनेभ्यः विद्वेषः, सच्चारित्रादि गुणानां सहज विकासं कर्तुं शक्नुमः। रुचीनां वैचित्र्यात् सर्वधर्म समभावः, स्वस्य च प्रियमात्मनः यथेच्छसि तथा कुरु इत्यादि शिक्षणात् बुद्धेः परतंत्र भावात् असहिष्णुतायाश्च दूरी भवन्ति, स्वतंत्र चिंतनाय उद्युक्ताश्च भवन्ति। संस्कृत महत्व संबंधिनः सूक्तयः सरस्वती श्रुतिमहिती श्रुतिमहती महीयताम् इत्यादि सूक्तयः प्राचीन साहित्यात् मया उल्लिख्यन्ते। सरस्वती श्रुतिमहती महीयताम् इति कालिदासेन उक्तम्। अमृतं मधुरं सम्यक् संस्कृतं हि ततोऽधिकम् देवभोग्यमिदं यस्मात् देवभाषेति कथ्यते इति मॉनियर विलियम्स इति संस्कृतज्ञस्य अभिप्रायः। भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। विना वेदं
विना गीतां विना रामायणी कथां विना कविं कालिदासं भारतं भारतं नहि। संस्कृतस्य सर्वप्रथम वैशिष्ट्यं तस्य धातुविषयक विज्ञानम् इति उच्यते। द्विसहस्राधिक धातूनाम् उल्लेखः विभिन्न धातुपाठेषु उपलभ्यते। अत्र विद्यमान शब्दानां सर्वेषाम् उत्पत्तिः धातुभ्यः इति उच्यते। धातुः इति एष शब्दः धा इति धातोः तुन् तु इति प्रत्यययोजनेन उत्पद्यते। धारयति शब्दान् इति अर्थः। सर्वं धातुजमाः शाकटायनः इति शाकटायनस्य उक्तिः। नाम च धातुजमाः इति आर्योक्तिः। शब्दयोनिश्च धातवः इति अमरः। शब्दानां प्रभवः धातुभ्यः इत्यर्थः। एवं प्रकृति प्रत्यय योजनेन शब्द प्रपंचः उत्पद्यते। यथा सर्वसृष्टिः सप्तधातुभ्यः जाता तथैव सर्वशब्दसृष्टिः मूलधातुभ्यः जाता इति मन्यते। द्विसहस्राधिक संख्यायां वर्तमानाः धातवः विभिन्न प्रत्ययैः योजनेन कोटि शब्दानां निर्माणाय प्रकल्पते। संस्कृते कति शब्दाः वर्तन्ते इति गणनाय प्रयत्नः बहुभिः कृतः, किन्तु कृतार्थताम् अप्राप्य श्रान्ताः सञ्जाताः। न तु केवलं विद्यमान शब्द प्रपंचः अपितु शब्दानां नवसृष्टिः भवितुम् अपि अवकाशः अस्ति इति तद् वृथा प्रयासः इति अनुभवः भवति। कानिचित् उदाह्रियन्ते अत्र। कृ इति धातुः डुक्रीकरणे इति धातुपाठः, हृ हरणे इति धातुः, आप्लु व्याप्तौ इति धातुः, आस उपवेशने इति धातुः, भूसत्तायां इण गतौ, ईक्ष दर्शने, कृश उल्लेखे, गम्रु गतौ, जि जये, भी भये, तप संतापे, दुदान दाने, दिश अतिसर्जने, दृशिर प्रेक्षणे, दुधाई धारण पोषणयोः, नी प्रापणे, पच पाके, पत गतौ, पा पाने, भ्रु धारण पोषणयोः, मन ज्ञाने, यति प्रयत्ने, या प्रापणे, युज योगे, रंज रागे, लप व्यक्तायां वाचि इति इत्यादयः धातवः। निरुक्तशास्त्र विषये किञ्चित्। दोषधिः इति शब्दः निरन्तर व्यवहार परिवर्तनेन ओषधिः इति शब्देन परिवर्तितः। धातु परिज्ञानं छात्राणां परम प्रयोजकं भवति। बहूनां शब्दानां वास्तविक अर्थबोधनाय तेषां प्रयोगाय च उपकारकं भवति। प्रादेशिक भाषा शब्दानां उत्पत्ति ज्ञानाय भवति। सम्यक् धातु विज्ञानं विना इतरेतर भाषासु लभ्यमान शब्दानां उत्पत्ति ज्ञानाय न प्रकल्पन्ते।
धात्वर्थ सहित शब्द ज्ञानं समाज उपकारी भवति। उदा वस्त्रमिति शब्दः वस आच्छादने इति धातोः उत्पन्नः। तेन वस्त्रम् इत्यस्य उपयोगः कियन्मात्रं भवति इति ज्ञातुं शक्यते। बहुषु जनेषु वस्त्राणां सम्मोहः भवति। तद् आच्छादनाय परिकल्पते इति ज्ञानं न भवति, किन्तु अलङ्करणाय च सौन्दर्यपोषणाय च इति मन्यन्ते। स्त्री इति शब्दो वर्तते। स्त्री इति शब्दः स्त्यै इति धातोः उत्पन्नः। स्त्यै सङ्घाते इति धातुः। त्यायेते शुक्रशोणितानि अस्याम् इति उत्पत्त्या स्त्री इति शब्दस्य उत्पत्तिः। आत्मा इति शब्दो वर्तते। अत सततगमने एकत्र न तिष्ठति, आत्मा इति एकत्र न तिष्ठति, सततगमनशीली भवति इति अर्थः। हंसः इति कश्चन पक्षिणः नाम। हस धातोः किञ्चित् आगम प्रक्रियया हंसः इति शब्दः परिकल्पितः। सिंहः इति जन्तोः नाम। हिंसां करोति इति अर्थेन हिंस धातोः अक्षराणां विपर्येण सिंहः इति शब्दः ज्ञातः। संस्कृत भाषायां समास रचनायाम् अन्यतमं वैशिष्ट्यं पश्यामः। एषा तु अन्य विदेशीय भाषासु न विद्यते एव। यद्यपि काम्पौण्ड वर्ड इति नाम्ना किञ्चित् शब्दज्ञानं भवति, तत्तु अपरिष्कृतमेव भवति समास रचना अभावात्। विशेषतः बहुव्रीहि समास रचना आंग्लादि भाषासु न विद्यते एव। समासकरणेन एकेनैव लघुशब्देन विपुलार्धक शब्दानां प्रयोग सामर्थ्यं भवति। केचन नूतन छात्राः संधि विषये क्लेशम् अनुभूय संधिं विना प्रयोगाय साहसं कुर्वन्ति। संधिकरणम् अस्माकं मुखसुखार्थं सहजतया अक्षराणां संश्लेषार्थं च भवति। अट्सन्धयः सर्वासु प्रादेशिक भाषासु प्रयुज्यन्ते एव। कानिचित् सुभाषितानि वदामः। येभ्यः अत्यन्तं प्रयोजकं परिज्ञानं शब्दानां द्वारा भवति। व्यर्थघोषणं कंठशोषणं। रत्नानि यत्नेन लभ्यन्ते। मधुरभाषिणः अमृतवर्षिणः। सहिष्णुरेव भविष्णुर्भवति। यादृशो देशः तादृशो वेषः। यादृशं सूत्रं तादृशं वस्त्रम्। आरोग्यमेव परमं सौभाग्यम्। भोजने आज्यं परमं राज्यम्। एकस्तु दोषः तत्रापि रोषः। अल्पभोजनं दीर्घजीवनं। यथा मूलं तथा चूलं। ये चलन्ति ते एव स्खलन्ति। निर्लज्जः सर्वत्र सज्जो भवति।
चरित्ररक्षा महती परीक्षा। अभावे शाकोऽपि मधुपाकायते। सर्वमपि रमणीयं प्रियं भवति। प्रमादो धीमतामपि। देहमलानि स्नानजलेन, मनोमलानि ज्ञानजलेन च शुध्यन्ति। एकापि कुलकामिनी सौदामिनी इव सर्वं कुलं चमत्करोति। यावत् श्वासाः तावत् आशाः। यादृशी मतिः तादृशी गतिः। मनसः तुष्टिः परमा पुष्टिः। धर्मतो भ्रष्टः सर्वतो नष्टः। एकः शब्दः सुष्ठु ज्ञातः सुष्ठु प्रयुक्तः स्वर्गे लोके कामधुक् भवति। यदि शिक्षा केवलम् उदरपूरणाय तर्हि भिक्षायां को दोषः। ऋणमुक्तिः महामुक्तिः। भूषणं गात्रे शोभते, शिक्षणं पात्रे शोभते। अर्चा देवानुरूपा, चर्चा समयानुरूपा। समस्या अनुरूपमेव समाधानं भवति। समाधानं रोचते। सदस्यानुरूपमेव व्याख्यानं रोचते। मौनं स्वीकारलक्षणं, यौनं विस्तारलक्षणं। स्वदेशे पूज्यते राजा, विद्वान् सर्वत्र पूज्यते। प्रत्यूषे उत्थानं, नियमित भोजन पानम्, आरोग्यस्य निधानम्। कन्या वरयते रूपं, माता वित्तं पिता ज्ञानं। बान्धवाः कुलमिच्छन्ति, मिष्टान्नमितरे जनाः। इत्यादयः लघु लघु वाक्यानि अखण्डं विज्ञानं बोधयन्ति। येषोऽपि कश्चन किञ्चन वैशिष्ट्यविषयः संस्कृतभाषायाम्। अरे